श्रीदत्तात्रेय षोडशावतारस्तोत्र श्रीयोगिराज अद्वयानन्दरूपाय योगमायाधराय च योगिराजाय देवाय श्रीदत्तात्रेय नमो नमः कमण्डलुधर करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले यस्तश्च ऊर्ध्वकरयो शुभशङ्खचक्रे वन्दे तम् अत्रीवरदं युक्तं। दिगम्बरावदूत दत्तात्रेयं शिवं शान्त इन्द्रनीलभं प्रभुम् आत्ममाया देवम् अवधूतं दिगम्बरं भस्मोद्दोलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुम् उदाराङ्गं दत्तात्रेयं नमाम्यहं कालाग्निशमनज्ञानानन्दैकदीपाय कालाग्निशमनाय च भक्तारिष्टविनाशाय नमोऽस्तु परमात्मने योगिजनवल्लभयोगविज्ञाननाथाय भक्तानन्दकराय च दत्तात्रेयाय देवाय रूपाय ते, ते नमः लीला, लीलाविश्वम्भराय लीला च दत्तात्रेयाय देवाय नमोऽस्तु सर्वसाक्षिणे सिद्धराज सिद्धाय देवाय परमात्मने सिद्धराजाय सिद्धाय मन्त्रदात्रे नमो नमः श्रीज्ञानसागर सर्वत्र अज्ञाननाशाय ज्ञानदीपाय चात्मने सच्चिदानन्दबोधाय श्रीदत्तात्रेय नमो नमः श्रीविश्वम्बरावदूत विश्वम्बराय देवाय भक्तप्रियकराय च भक्तप्रियाय देवाय नामप्रियाय ते नमः मायमुक्तावदूत मायामुक्ताय शुद्धाय माय गुणहराय ते शुद्धबुद्धात्मरूपाय नमोऽस्तु परमात्मने धत्तावधूतस्वमाय गुणगुप्ताय मुक्ताय परमात्मने सर्वत्र अज्ञाननाशाय देवदेवाय ते नमः आदिगुरुचिदात्मा ज्ञानरूपाय गुरवे ब्रह्मरूपिणे दत्तात्रेयाय देवाय नमोस्तु परमात्मने शिवरूपदत्तात्रेय संसारदुःखनाशाय हिताय परमात्मने दत्तात्रेयाय देवाय नमोऽस्तु परमात्मने देवदेव सर्वापराधनाशाय सर्वपापहराय च देवदेवाय देवाय नमोस्तु परमात्मने दिगम्बरदत्त दुःखदुर्गतिनाशाय दत्ताय परमात्मने दिगम्बराय शान्ताय नमोस्तु बुधिसाक्षिणे श्यामकमललोचन अखण्डाद्वैतरूपाय निर्गुणाय गुणात्मने कृष्णाय पद्मनेत्राय नमोस्तु परमात्मने